येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं। श्रौत्रार्हन्तीक्षणैर्पुण्यैर्महर्षिभिरहर्दिवं तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतराम्। इदानीम् आरम्भं कुर्मः। वयं ह्यस्तन विषयः तस्य अग्रे अनुवर्तनं कुर्मः। ह्यः अस्माकं चर्चायाः विषयः आसीत् नन्दिग्रहि पचादिभ्यो लुणिन्यचः इति। नन्दिग्रहि पचादिभ्यो लुणिन्यचः इति सूत्रम् अस्माकं चर्चाविषयः। तत्र गणत्रयं दर्शितं। नन्दी, नन्द्यादिगणः, ग्रह्यादिगणः, पचादिगणः इति गणत्रयम्। एतेभ्यः गणेभ्यः यथासङ्ख्यं प्रथमगणात् एकनिमेषः क्षम्यताम्। तत्र तर्हि ग्रह्यादिगणेभ्यः णिनि, पचादिगणेभ्यः पचादिगणपठितशब्देभ्यः अच् इति प्रत्ययाः भवन्ति इति वयं ह्यः दृष्टवन्तः। नन्द्यादेः ल्युः, ग्रह्यादेः णिनिः, पचादेः अच् स्यात् इति तत्र एवमस्ति। एतद् वयम् एतावत्पर्यन्तं वयं दृष्टवन्तः। प्रथमपङ्क्तिः। तदनन्तरं पुनः तत्र अपरा पङ्क्तिः अस्ति। तत्र नन्दयति इति नन्दनः इति रूपमपि वयं दृष्टवन्तः। नन्दयति इति नन्दनः। इदानीम् इतः अग्रे वयं गच्छामः। तत्र जनम् अर्दयति इति जनार्दनः। अत्र अस्मिन् गणे अपरः शब्दः अस्ति जनार्दनः इति गणः इति शब्दः। जनार्दनः इति तत्र शब्दे जनम् अर्दयति, जनम् अर्दयति इति तत्र जनार्दनः इति तत्र रूपं भवति। तत्र जनम् अर्दयति इति तत्र यदा एवमस्ति तत्र जनान् दुष्टान् जनान् नाशयति इत्यर्थे वा स्वीकर्तुं शक्यते, अथवा भक्तजनान् स्वस्थानं प्रति नयति इत्यर्थे अपि वा भवतु, एवम् अस्ति। तर्हि अर्दि इति धातु भवति तत्र। जनम् इति शब्दपूर्वक तत्र अर्धधातु भवति। तत्र धातुं वयम् एकवारं पश्यामः। तत्र किमस्ति, अर्ध इति धातु अस्ति। पश्यतु, अर्ध गतौ याचने च इति भुवादिगणे अस्ति। तस्मात् इति एक धातु अस्ति। अर्धहिंसायाम् इति अपर धातु अस्ति। तत्र एकनिमेषः भवति एतत् उद्घाटयितुं।
यदा वेदस्य उद्घाटनपर्यन्तं वयं किञ्चित् उद्घाटितमस्ति। अर्दयति इति पश्यतु। चुरादिगणे अर्धहिंसायां यदा दुष्टान् जनान् नाशयति इत्यर्थे तत्र जनम् अर्दयति, तत्र दुष्टं जनम् अथवा सज्जनानां नाशः न भवति, दुष्टं जनम् अर्दयति इति तत्र जन उपपदपूर्वक तत्र अर्धधातु भवति। अर्दयति, अर्दयतः, अर्दयन्ति इति तत्र णिच् प्रत्ययः विकल्पेन भवति, उभयतापि रूपं भवति। अर्दति, अर्दतः, अर्दन्ति इत्यपि अस्ति। तत्र विशेषविवरणं दत्तमस्ति। आदृशाद् वा अनेन गणसूत्रेण अस्मात् धातोः णिच् प्रत्ययः विकल्पेन भवति। निजभावपक्षे परस्मैपदस्य प्रत्ययाः एव विधीयन्ते इति नियमः। तर्हि अर्दयति इत्यपि रूपमस्ति, अर्दति इत्यपि रूपमस्ति, उभयतापि तत्र रूपाणि भवन्ति। तर्हि जनशब्दः, जनशब्दात् तत्र शब्दपूर्वक अर्धि इति अस्ति, तस्मात् अर्ध इति धातुं स्वीकुर्मः, जनम् अर्ध इति भवति। प्रक्रियां वयं पश्यामः। तत्र एवमस्ति, जन इति शब्दः, अम् इति प्रत्ययः, जनम् इति द्वितीय प्रत्ययः, द्वितीय एकवचनस्य। तदनन्तरं धातु अर्ध धातु, तदनन्तरं पुनः ल्यु प्रत्ययः, ल्यु प्रत्ययः भवति। एवम् अस्ति स्थितिः, एवं स्थितिः, अर्थात् जन अम् अर्ध ल्यु इति स्थितिः अस्ति अत्र। एवं स्थितौ तत्र किं भवति, जन अम् इति तत्र समासः भवति, उपपदसमासः भवति। तर्हि द्वितीय विभक्ति प्रत्ययस्य लोपः भवति, सुपु धातु प्रातिपदिकयोः इति तत्र अम् इति प्रत्ययस्य लोपः भवति। तर्हि तत्र केवलम् इतः परं जन इति शब्दः भवति, अर्ध इति धातु भवति, अर्धु इति धातु भवति, अनन्तरं लकारस्यापि लोपः, तर्हि यु इति भवति, जन अर्ध यु इति भवति। तत्र एवमस्ति, जन अर्ध यु इति स्थिते तत्र सवर्णदीर्घः भवति। एतयोः द्वयोः मध्ये जन प्लस् अर्ध सवर्णदीर्घे जनार्ध भवति। यु इत्यस्य स्थाने नन्दिग्रहि पचादिभ्यो लुणिन्यचः इति सूत्रेण तत्र किं भवति, योरनाकौ इति सूत्रेण तत्र अन इति आदेशः भवति। तर्हि सवर्णदीर्घः जनार्दन, जनार्द इति भवति, जनार्द इति भवति तत्र सवर्णदीर्घे सति। अनन्तरं यु इत्यस्य स्थाने अन इति आदेशः भवति। तर्हि जनार्द अन एवं मिलित्वा संहितायां जनार्दनः इति भवति। संहितायां तत्र जनार्दन इति प्रातिपदिकं भवति, जनार्दन इति प्रातिपदिकं भवति। तस्मात् सुप्रत्ययः, सुप्रत्यये ऋत्वे विसर्गे जनार्दनः इति तत्र रूपं भवति। जनार्दनः इति तत्र प्रथमं रूपं भवति। तर्हि प्रक्रिया इदानीं स्पष्टा जाता। एवमस्ति, अर्धधातोः रूपं भवति इति एकं रूपम् अभवत्। तर्हि अपरं तत्र किमस्ति इति वयं पश्यामः। नन्दयति इति नन्दनः, जनम् अर्दयति इति जनार्दनः, मधुं सूदयति इति मधुसूदनः इति अग्रिमः शब्दः। मधुं सूदयति इति मधुसूदनः इति, मधु नामक दैत्यं मारितवान् इति विष्णुः, सूदयति इति नाशयति, सूद धातु पश्यामः। सूद इति धातु अस्ति, सूदक्षरणे हिंसायाम् इति अस्ति। अनन्तरं तत्र चुरादिगणस्य अस्ति खलु, सूदयति इति अस्ति। सूदयति, सूदयतः इति उभयपदी अस्ति चुरादिगणे। मूलधातु अस्ति शूद इति धातु अस्ति, शूद धातु, क्षरणे हिंसायां च इति मूलधातु।
क्षरणे हिंसायां च। तस्मात् धात्वादेः शः सः इति तत्र एतेन सूत्रेण तत्र किं भवति? धात्वादेः शः सः इति सूत्रेण तत्र षकारस्य स्थाने सकारः भवति, सकारः भवति, तर्हि सूद इति भवति। तस्य प्रथमपुरुषे एकवचने सूदयति इति शब्दः। मधुं सूदयति इति मधुसूदनः। मधु नाम असुरः, मधु नाम असुरः दैत्यः, तं नाशितवान् मारितवान् इति अर्थे अत्रापि एवमेव प्रक्रिया भवति। प्रक्रिया समाना अस्ति, तत्र अधिकविवरणस्य आवश्यकता नास्ति। मधु अनन्तरं मधु अम् इति भवति खलु, मधु अम् इति भवति। सूद इति धातु, सूद इति धातु, तस्मात् ल्यु प्रत्ययः, तस्मात् ल्यु प्रत्ययः एवम् अस्ति, प्रक्रिया एवं भवति। तत्र पश्यामः इदानीं पूर्ववत्, एतत् सर्वं पूर्ववत् भवति। उपपदसमासः, अम् इत्यस्य लोपः, युवोरनागौ इति सूत्रेण यु इत्यस्य स्थाने अन आदेशः। तर्हि एतत् सर्वं भवति चेत् किं भवति? मधु इति भवति, अनन्तरं सूद इति भवति, मधु सूद अनन्तरम् अन इति भवति। पश्यतु, अन इति भवति। मधु सूद अन मिलित्वा मधुसूदन इति भवति। मधुसूदन इति भवति। तस्मात् इदानीं प्रातिपदिकसंज्ञाय सति प्रथम एकवचने सुप्रत्ययः, सुप्रत्ययस्य पुनः ऋत्वं भवति, तदनन्तरं पुनः ऋ भवति, तदनन्तरं पुनः तस्य विसर्गः भवति। एवं मधुसूदनः इति रूपं भवति। मधुसूदनः इति, मधुं सूदयति इति मधुसूदनः इति रूपसिद्धिः। एतत् जातं। तदनन्तरं पश्यामः वयम् इदानीं कौमुद्याम् अग्रिमम् उदाहरणं किमस्ति इति वयं पश्यामः। कौमुदीं पश्यामः एकवारं। तत्र किमस्ति? जनमर्दयति जनार्दनः मधुसूदनः इति जातं। विशेषेण भीषयति इति विभीषणः इति शब्दः। विशेषेण भीषयति इति विभीषणः, विभीषणशब्दस्य व्युत्पत्तिं दर्शयति। विभीषणशब्दः विशेषेण भीषयति इति, यदा विशेषरूपेण सः भाययति इति कृत्वा तद् कथमागतम् इति न जानामि। विभीषणः कं भायितवान् इति अहं न जानामि, कदाचित् रावणं भायितवान् स्यात्। विशेषरूपेण भाययति, भीषयति इत्यर्थे भीभये इति धातुः अस्ति। भीभये ञि इति उपसर्गपूर्वकधातुः अस्ति। ञि इति अनुबन्धः अस्ति तस्य पुरतः। भये इति अस्ति धातु। निभीभये इति जुहोत्यादिगणे अस्ति धातु। निभीभये इति जुहोत्यादिगणे धातुः अस्ति। निभीभये भवन्तः जानन्ति, रूपं तु भवन्तः जानन्ति। बिभेति, बिभेति, बिभितः, बिभीतः, बिभ्यति, बिभेषि, बिभितः, बिभीत, बिभिध, बिभीथ, बिभेमि, बिभिवः, बिभीवः, बिभिमः, बिभीमः इति सिद्धरूपं भवति जुहोत्यादिगणे। बिभेति, बिभितः, बिभ्यति इति सिद्धरूपं तत्र। तर्हि एवं निभीभये इति धातुः अस्ति तत्र। तस्मात् धातोः एतद् रूपं भवति, तस्मात् धातोः एतद् रूपं निष्पन्नं भवति। तर्हि पश्यामः वयं तत्र एवमस्ति। विशेषेण भीषयति इति अस्ति। विशेषेण भीषयति इति तत्र वि उपसर्गपूर्वक भी धातु, वि उपसर्गपूर्वक भी धातु भवति।
एवं भवति। विभी इति भवति। अनन्तरं तस्य तत्र किं भवति इत्युक्ते तत्र हेतुमति च इति एकं सूत्रमस्ति। हेतुमति च इति एकं सूत्रमस्ति। हेतुमति च इति सूत्रेण तत्र निच् प्रत्ययः भवति। निच् प्रत्ययः भवति। निच् प्रत्ययः भूत्वा तस्य अनन्तरं धातोः शुक् इति एक आगमः अपि भवति। तदर्थम् एकं सूत्रमस्ति। भियो हेतुभये शुक् इति एकं सूत्रमस्ति। सूत्रं दर्शयामि अहं। किमस्ति? भियो हेतुभये शुक् इति एक शुक् आगमः भवति। भियो हेतुभये शुक् इति अस्ति। अर्थात् भी इत्येतस्य हेतुभये अर्थे, हेतु इत्यर्थे भये अर्थे शुक् आगमः भवति नौ परतः। नौ परतः इति अस्ति। तर्हि तत्र एवं भवति। भी धातोः इदानीं किं जातम्? एकं तु निच् प्रत्ययः भवति। भी धातोः निच् प्रत्यय, निच् इति प्रत्ययः भवति। निच् प्रत्ययः भवति चेत् इ इति भवति निच् प्रत्ययः। मूलधातु एवं भवति। एक निच् प्रत्ययः भवति। तदनन्तरं पुनः वि भी अनन्तरं निच् निच् प्रत्ययः भवति चेत् तत्र निच् प्रत्यये नकार चकारयोः लोपः भवति। इकारः भवति। तदनन्तरं शुक् इति आगमः भवति। शुक् इति आगमः भवति। शुक् इति आगमः भवति। एवं स्थितिः अस्ति। विभीष विभी शुकागमे अनुबन्धलोपे किं भवति? अनन्तरं भी इ इति सवर्णदीर्घः भवति। तर्हि तत्र किं भवति? मूलतः नै एकनिमेषः। हेतुभये शुक् इति आगमः भवति। विभीषि विभीष इति भवति। आम्, एकनिमेषः। शुक्कागमः भवति खलु। शुक्कागमः भवति चेत् शुक् धातोः शुक्कागमः भवति। अत्र भवति निच्। शुक् इति भवति। विभीषि इति भवति। शुक्कागमस्य शुक्कागम उत्तरं भवति। रैट्। इदानीं पश्यामः वयं। वि भी ष विभीष इ इति भवति। विभीष इ इति शुका मिलित्वा किं भवति? विभीषि इति भवति। एतत् मिलित्वा कथं भवति? विभीषि इति भवति। विभीषि इति भवति। विभीषि इति भवति चेत् विभीषि इति शब्दात् तत्र किं भवति? विभीषि इत्यस्मात् अन इति भवति। ल्यु प्रत्ययः। ल्यु प्रत्यये सति अन आदेशः विभीषि इति भवति। अन इति भवति। रैट्। एवं भवति। इदानीं तत्र नेरनिटि इति एकं सूत्रमस्ति। नेरनिटि इति एकं सूत्रं। तद् किञ्चित् एकवारम् अहं सूत्रं दर्शयामि। एतत् कुत्रचित् आवश्यकं भवति। नेरनिटि इति सूत्रमस्ति। नेरनिटि इति सूत्रेण तत्र एतस्य लोपः भवति। कस्य लोपः भवति? तत्र निच् प्रत्ययस्य लोपः भवति। तत्र अनिडादौ आर्धधातुके नेः लोपः भवति। अनिडादौ इट् रहित आर्धधातुके नेः लोपः भवति। इति एकं सूत्रम् एकवारं स्मरतु। नेरनिटि इति सूत्रम् एकवारं स्मरणे स्थापयतु। तेन किं भवति इत्युक्ते अत्र षकारोत्तर इकारः यदस्ति तस्य लोपः भवति। तर्हि किं भवति? वि भी ष विभि
विभीष अनन्तरम् अन इति भवति। विभीष अन इति भवति। विभीषण इति भवति। मिलित्वा इदानीं संहितायां किं भवति? विभीषण इति भवति। विभीषण इति भवति। विभीषण नकारस्य णत्वं भवति। विभीषण इति भवति, तस्य नकारस्य णत्वं भवति। नकारस्य णत्वे विभीषण इति भवति। नकारस्य तत्र भवन्तः जानन्ति, तत्कुपाङ्गं व्यवायेपि इति सूत्रं भवन्तः जानन्ति। तेन विभीषण इति शब्दस्य व्युत्पत्तिः भवति। तस्मात् सुप्रत्यये ऋत्वे विसर्गे विभीषणः इति रूपं भवति। विभीषणः इति रूपं। स्पष्टता जाता इति मन्ये। विशेषेण भीषयति इति स्पष्टता कुत्र न जाता स्यात्? कं भीषितवान् विभीषणः इत्यत्र अस्पष्टता भवति। अन्य सर्वं स्पष्टमस्ति। अग्रे गच्छामः। अग्रिमम् उदाहरणं किमिति पश्यामः। विशेषेण भीषयति इति विभीषणः इति रूपं सिद्धं। सिद्धरूपं जातं। लवणः इति शब्दः। लवणः इति शब्दः कथं व्युत्पद्यते इति तत् पश्यामः वयं। लवणशब्दस्य व्युत्पत्तिः अस्ति तत्र लून्यधातु लून्यछेदने इति लवणः इति शब्दः अस्ति। लवणः लून्यछेदने इति धातोः निष्पन्नः शब्दः। तत्र छेदनं कृत्वा लवणम् उत्पादयति वा इति कदाचित् एवमेवं स्यात्। यदा लवणमेवं बृहत् मात्रेण निर्माणं भवति ततः एकैकं किञ्चित् कर्तयित्वा स्वीकरोति, तदा स्यात्। एनिवे तत्र शब्दस्य व्युत्पत्तिः एवमस्ति। लून्यधातोः अस्ति। लून्यलवने इति धातु अस्ति। लून्यलवने इति धातु। लून्यछेदने इति धातु। लून्यछेदने लुनाति लुनीतः लुनन्ति इति क्रादिगणे भवति। उभयपदी लुनीते इत्यपि रूपमस्ति। सकर्मकधातुः अस्ति। सेट् अस्ति। लुनादि लुनीतः लुनन्ति इति लून्यछेदने इत्यर्थे। टु कट्, टु प्लग्, टु डिस्ट्राय् इत्याद्यर्थे तत्र टु डिसाल्व् अपि अर्थः अस्ति। कदाचित् तस्मिन् अर्थे स्यात्। लवणं तु डिसाल्व् भवति खलु, तदपि सोऽपि अर्थः स्यात् तत्र लवणशब्दस्य। टु डिसाल्व् इत्यर्थे कदाचित् भवितुमर्हति। लवण इति लवणशब्दात् लावण्यम् इति शब्दः भवति, तद्धितं रूपम्। अस्तु, तर्हि लून्य अत्र किमपि करणीयं नास्ति। अत्र अत्यन्तं सरला प्रक्रिया। लू धातु लून्यलवने इति लू धातु भवति। लू धातोः ल्यु प्रत्ययः भवति। लू धातोः ल्यु प्रत्ययः भवति। लू धातु ल्यप् प्रत्ययस्य अन इति आदेशः। अन इति आदेशः लू अन इति भवति। लू अन इति स्थिते तत्र किं भवति? लू इति भवति लू आर्धधातुकगुणः। सर्वधातुक अर्धधातुकयोः इति गुणः लो इति भवति। अन लो इति अन भवति। तदनन्तरम् अवादेशः भवति। तर्हि एचोयवायावः इति अवादेशे किं भवति? ल अव अन इति भवति। तर्हि मिलित्वा संहितायां ल अव अन इति मिलित्वा लवण इति भवति। लवण इति शब्दः भवति। लवण इति भवति। अत्र नकारस्य णत्वं निपातनमस्ति। आचार्यस्य निपातः अस्ति। अत्र निपातनमस्ति। गणे लवणशब्दः प्रयुक्तः। अत्र सूत्रेण न भवति। अत्र तद् नकारस्य नकारं भवितुं किमपि निमित्तं नास्ति। तत्र नकारस्य नकारनिमित्तत्वं किमपि नास्ति। तेन कारणेन तत् किं नन्द्यादिगणे निपातनात् णत्वं। कारणं नन्द्यादिगणे अयं शब्दः पठितः अस्ति। नन्दिग्रहिपचादिभ्यो लुणिन्यचः इति सूत्रे तत्र नन्दी इति गणः अस्ति। गणे
अयं शब्दः आगतः, अयं शब्दः गणे पठितः, गणे पठितः चेत् अस्माभिः किमपि न चिन्तनीयं, तर्हि तदेव भवति इति अस्माभिः चिन्तनीयम् इति। तत्र पश्यतु, अत्र लवणः इति शब्दः गणे अस्ति, लवणः इति शब्दः अत्र गणे अस्ति। गणपठितत्वात् साधु, गणपठितत्वात् निपातनं, तत्र तेन विशेषसूत्रं किमपि न भवति, तत्र साक्षात् नकारस्य नकारः भवति, लवण इति भवति, तत्र विशेषतया सूत्रस्य सूत्रं न स्यात् इति भवति। तस्मात् सुप्रत्ययः, सुप्रत्यये रुत्वे विसर्गे प्रातिपदिकसंज्ञा, एतत् सर्वं पूर्ववत् कृतद्धितिकसमासाश्च इति प्रातिपदिकसंज्ञा, सुप्रत्ययः रुत्वे विसर्गे लवणः इति रूपं भवति, लवणः इति तत्र रूपं भवति इति अस्ति। अग्रे अग्रे गच्छामः। नन्द्यादिगणे एतत् सूत्रे उक्तं, नन्द्यादिगणे निपातनात् णत्वम् इति उक्तं, नन्द्यादिगणे निपातनात् णत्वम् इति वाक्यं तत्र एतस्मिन् विषये उक्तम्, अर्थात् लवणशब्दस्य नकारस्य णत्वविषये इति। एतावत् पर्यन्तं नन्द्यादिगणस्य विषयः प्रतिपादितः। अन्येपि बहवः शब्दाः सन्ति, भवन्तः तदनन्तरं द्रष्टुं शक्नुवन्ति, यदा विभीषणः, लवणः, चित्तविनाशनः, कुलदमनः, शत्रुदमनः इत्यादि शब्दाः तत्र सन्ति। इतोपि पूर्वमपि सन्ति, पश्यतु, नन्दनः, वासनः, मदनः, दूषणः, साधनः, वर्धनः, शोभनः, रोचनः, तपन, दमन, जल्पन, रमण, दर्पण इत्यादि बहवः शब्दाः नन्द्यादिगणे सन्ति। एतेषां सर्वेषामपि शब्दानां प्रक्रिया एवमेव भवति, एवमेव वेदस्य प्रक्रिया भवति, तत्र समानमस्ति सर्वत्र। अग्रे इदानीं नन्दिग्रही, इदानीं ग्रहीतः आरभ्य अन्ये ये शब्दाः भवन्ति, ग्रह्यादिगणे पठितशब्दानां वयं पश्यामः, तत्र एतावत् पर्यन्तं तत्र तस्मिन् विषये भवति। पश्यतु, ग्राही, स्थायी, मन्त्री, विषयी, वृद्ध्यभावो निपातनात् इति विषयः प्रतिपादयामि। विषयी, इह षत्वमपि, परिभावी, परिभवी, पाक्षिको वृद्ध्यभावो निपात्यते इति एतावत् पर्यन्तं तत्र ग्रह आदिगणस्य विषयः। ग्रह आदिगणः, तत्र ग्रह आदिगणे के ये शब्दाः भवन्ति? ग्रह, उत्साह, उद्दस, उद्भास, स्था, मंत्र, सम्मर्द, ग्राही, उत्साही इत्यादि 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 शब्दाः भवन्ति। एतद् बहुदीर्घः गणः, बहवः शब्दाः सन्ति, गणपाठं द्रष्टुं शक्नुवन्ति भवन्तः। अत्र उदाहरणार्थं द्वित्राणि रूपाणि दत्तानि सन्ति, तानि रूपाणि वयम् इदानीम् अस्मिन् सन्दर्भे पश्यामः। तत्र प्रथमं रूपमस्ति, तत्र ग्रहग्राही, गृह्णाति इति भवति। तत्र एवमस्ति, ल्युणिन्यचि, निनि इति प्रत्ययः भवति, अत्र निनि इति प्रत्ययः भवति। ग्रहादिगणपठितशब्देभ्यः निनि इति प्रत्ययः भवति। निनि प्रत्ययः भवति चेत् किं किं भवति? निनि प्रत्ययः भवति चेत् तत्र एवमस्ति, नकारस्य संज्ञालोपः भवति, इकारस्यापि तत्र अन्ते इकारस्यापि संज्ञालोपः भवति, अवशिष्येत इन् इति अवशिष्येत, अनुबन्धलोपानन्तरम् इन् इति अवशिष्येत, इन् इति अवशिष्येत। पुनः तत्र सामान्यतः अत उपधायाः इति वृद्धिरपि भवितुमर्हति। तर्हि नकारान्तरूपं भवति। यदा ग्राही अस्ति चेत् ग्राही, ग्राहिन् इति प्रातिपदिकं भवति, ग्राहिन्। ग्राही, ग्राहिणौ, ग्राहिणः इति सिद्धरूपं भवति। निनि प्रत्ययः भवति चेत् नकारान्तरूपाणि भवन्ति। नकारान्त, ग्राहिन्, मन्त्रिन्, मन्त्री, मन्त्रिणौ, मन्त्रिणः, स्थायी, स्थायिनौ, स्थायिनः इत्यादि रूपाणि भवन्ति। निनि प्रत्ययान्त शब्दाः एते। तत्र प्रथमं रूपमस्ति ग्रही इति अस्ति। ग्रह इति धातु, ग्रह धातोः ग्रह ग्रहणे ग्रह धातु अस्ति, ग्रह उपादाने इति धातु अस्ति। ग्रह उपादाने इति धातु
ग्रह उपादाने इति टू टेक, टू एक्सेप्ट, टू ऑब्टेन इत्यादिषु अर्थेषु ग्रह उपादाने इति धातु रूपमस्ति। तत्र पश्यतु उभयपदी अस्ति। गृह्णाति, गृह्णीतः, गृह्णन्ति, गृह्णासि, गृह्णीतः, गृह्णीथ, गृह्णामि, गृह्णीवः, गृह्णीमः इति रूपम्। अपरं रूपं तत्र आत्मनेपदी अपि तत्र दत्तमस्ति। गृह्णीते, गृह्णाते, गृह्णते, गृह्णीषे, गृह्णाते, गृह्णीत्वे, गृह्णे, गृह्णावहे, गृह्णामहे इति आत्मनेपदी अपि रूपमस्ति। तस्मात् एवं भवति प्रक्रियायां। प्रक्रिया पश्यामः एकवारं। तत्र मूलधातु अस्ति अस्माकं हस्ते ग्रह इति मूलधातु। ग्रहधातोः ग्रह इति धातु प्रत्ययः अस्ति निनि, निनि प्रत्ययः। निनि प्रत्ययः निनि प्रत्ययः भवति। अनुबन्धलोपः भवति। अनुबन्धलोपे सति तत्र ग्रह इति धातु भवति। अनन्तरम् इन् इति प्रत्ययः भवति। इन् इति प्रत्ययः भवति। नकारस्य संज्ञालोपः चुटु, अनन्तरम् इकारस्य उपदेशः च अनुनासिक इत्, तर्हि इत्संज्ञालोपः ग्रह इन् इति भवति। ग्रह इन् भवति चेत् तत्र उपधाभूतस्य अकारस्य वृद्धिः भवति। अत उपधायाः इति सूत्रम् अस्माभिः स्मर्तव्यम्। अत उपधायाः इति सूत्रेण तत्र किं भवति, उपधा वृद्धिः भवति। उपधा वृद्धिः भवति चेत् किं भवति, एवं भवति। ग्राह इन् इति भवति। मिलित्वा किं भवति, ग्राहिन् इति भवति। ग्राहिन् इति शब्दः भवति। ग्राहिन् इति प्रातिपदिकं भवति। ग्राहिन् इति प्रातिपदिकात् नकारान्तरूपाणां यदा भवति प्रातिपदिकसंज्ञा सुप्रत्ययः भवति। सुप्रत्ययः भूत्वा ग्राहिन् इति भवति। तत्र ग्राही इति अस्ति खलु, ग्राही इति भवति। नकारान्तरूपाणां स्थितिम् एकवारं द्रष्टव्यं भवति। तत्र किं भवति, एकं सूत्रम् अस्ति, शौच इति एकं सूत्रमस्ति। शौच इति सूत्रेण तत्र हकार उत्तर इकारस्य दीर्घः भवति। किं सूत्रं, शौच। तत्र शौच इति सूत्रेण तत्र किं भवति, एवं भवति। ग्राहीन इति भवति। सुप्रत्ययः अस्ति। ग्राहीन सु इति भवति। तदनन्तरं पुनः किं भवति, सुप्रत्ययस्य हल्ङ्याभ्यो दीर्घसुतिस्य पृक्तं हल् इति सूत्रेण तस्य लोपः भवति सुप्रत्ययस्य। तर्हि ग्राहीन इति भवति। तदनन्तरं पुनः नका एकं रूपं दर्शयामि, अपरम् अन्यं ददामि। तत्र नकारस्य नलोप प्रातिपदिकान्तस्य इति सूत्रेण नकारस्य लोपः भवति। एवं ग्राही इति सिद्धरूपं भवति। एकं रूपं दर्शितवान्। एवं एवं प्रक्रिया भवति। पश्यतु, ग्रहधातु, तस्मात् नन्दिग्रहि पचादिभ्यो लुनिन्यचः इति निनि प्रत्ययः। निनि प्रत्यये सति तत्र किं भवति, नकार इकारयोः लोपः इन्, ग्रह इन्, अतोपधायाः इति वृद्धि, ग्राह इन्, ग्राहिन् इति भवति। प्रातिपदिकसंज्ञा सुप्रत्ययः, शौच इति दीर्घः, ग्राहीन सु, ग्राहीन् ग्राही इति एतस्य प्रक्रिया भवति। नकारान्तरूपाणाम् एवं एवं सामान्यतः सन्दर्भानुसारं प्रक्रियायां भेदः भवति। परन्तु एवं ग्राही, गृह्णाति इति ग्राही इति अर्थः। गृह्णाति, गृह्णाति इति, गृह्णाति इति इत्यर्थे कर्तृर्थे, गृह्णाति इति कर्तृर्थे तत्र ग्राही इति शब्दः व्युत्पद्यते। अग्रे गच्छामः। तदनन्तरं स्थायी इति शब्दः। स्थायी इति शब्दः भवति। स्थायी इति किमस्ति, ष्ठा गतिनिवृत्तौ इति धातुः अस्ति। का धातुः अस्ति, ष्ठा धातु। ष्ठा गतिनिवृत्तौ इति अस्ति। एवमस्ति। मूलधातुः अस्ति ष्ठा। ष्ठा धातुः अस्ति। मूलतः स्था इति नास्ति, ष्ठा अस्ति। षकारस्य सकारः भवति। षकारस्य सकारः भवति चेत् ठकारस्य ठकारत्वं भवति। तर्हि एवं स्था इति भवति।
तिष्ठति तिष्ठतः तिष्ठन्ति इति स्था धातोः तिष्ठ इति आदेशः भवति तेन कारणेन तत्र प्रथमं लट् लकारे तत्र एवं भवति चतुर्षु सार्वधातुकलकारेषु एवं भवति अन्यत्र तु अर्धधातुकलकारेषु तु एवं भवति तस्थौ स्था एव भवति तस्थौ तस्तदुः तस्तुः इत्यादि रूपाणि भवन्ति राइट तर्हि स्था धातोः वयं कथं प्रक्रिया भवति स्था धातु इदानीं भवन्तः अपि कर्तुं शक्नोति भवन्तः एकवारं प्रयत्नं कुर्वन्तु स्था धातु अस्ति अनन्तरं किं भवति निनि प्रत्ययः निनि प्रत्यये इन् इति भवति निनि इति पूर्णं न लिखामि इन् इति भवति अग्रे किं भवति नित् अस्ति खलु नित् अस्ति चेत् आकारान्त तत्र किं भवति आतो युक् छिन् कृतोः इति युक् आगमः भवति आतो युक् छिन् कृतोः इति किं भवति युक् आगमः भवति तर्हि स्था य अरे स्था भवति स्था अनन्तरं युक् युक् मध्ये युक् इति भवति युक् आगमे तु अनुबन्धलोपे य इति अवशिष्यते अनन्तरम् इन् इदानीम् अभवत् प्रातिपदिकम् अभवत् किं भवति प्रातिपदिकं स्थायिन् इति प्रातिपदिकं भवति स्थायिन् इति प्रातिपदिकं भवति राइट तस्मात् सुप्रत्ययः पुनः अन्य पूर्वं यदा उक्तं तदेव शौच इति दीर्घः नलोप प्रातिपदिकान्तस्य इति नकारलोपः हल्ङ्याभ्यो दीर्घात् सुतिस्य पृक्तं हल् इति सूत्रेण सुप्रत्ययस्य लोपः एतत् सर्वं भवति तर्हि किं भवति स्थायी इति भवति स्थायी तिष्ठति इति स्थायी तिष्ठति इति स्थायी इति तस्य विवरणं तिष्ठति इति स्थायी इति अस्ति इतोपि अग्रिमम् अस्ति अग्रिमधातु अस्ति अग्रिमं किं रूपम् अस्ति मन्त्री इति शब्दः मन्त्री मन्त्री इत्युक्ते मन्त्रयति इति मन्त्री मन्त्रयति इति मन्त्री इति मन्त्र मन्त्री एकनिमेषः धातुं दर्शयामि किं धातु अस्ति तत्र मत्रि इति धातु अस्ति खलु मत्रि एकवारं पश्यतु मत्रि इति एवं धातु अस्ति एतत् धातु अस्ति मत्रि इति धातु भवति तत्र आत्मनेपद धातु अस्ति इदित् अस्ति इत्युक्त्वा निच् प्रत्ययः भवति विकल्पेन भवति तत्र मन्त्रति मन्त्रतः मन्त्रन्ति इति रूपं भवति मन्त्रति मन्त्रतः टु कन्सल्ट् टु अड्वैस् तस्मात् मन्त्री इति वदति खलु मन्त्री गुप्तपरिभाषणे इति धातु अस्ति मन्त्री गुप्तपरिभाषणे इतितो नुम् धातोः इति सूत्रेण तत्र नुम् आगमः भवति तेन कारणेन मन्त्र इति भवति मन्त्री इति इकारः लुप्यते मत्र इति भवति वयं जानीमः तत्र इदित् धातु अस्ति इदित् धातु अस्ति इति कृत्वा इदितो नुम् धातोः इति सूत्रेण तत्र नुम् आगमः भवति चेत् मन्त्र इति भवति धातु मन्त्र इति भवति मन्त्र गुप्त परिभाषणे इति धातोः अर्थः तत्रापि एवमेव भवति इदानीं प्रक्रिया दर्शनीया इति तथा नास्ति मन्त्र इति भवति मन्त्र इन् भवति मन्त्र अनन्तरम् इन् तत्र किं भवति मन्त्रयते इति मन्त्री इति अस्ति मन्त्रयते इति मन्त्री इति तत्र मन्त्र इन् मन्त्रिन् इति भवति यणादेशः ऋकारस्य स्थाने यणादेशे किं भवति इको यणचि मन्त्रिन् एवं भवति प्रातिपदिकं मन्त्रिन् इति प्रातिपदिकं मन्त्रिन् इति प्रातिपदिकात् सुप्रत्यये यथा पूर्वं विभक्ति कार्ये
विभक्तिकार्ये मन्त्री इति रूपं भवति। एवं भवति, मन्त्री इति रूपं भवति। मन्त्र इन्न तत्र यणादेशः मन्त्रिन्, मन्त्रिन्सु सुप्रत्यये सुप्रत्यये अनन्तरं तस्य यथा पूर्वं विभक्तिकार्ये मन्त्री इति रूपं भवति। विषयी इति रूपमस्ति। विषयी इति रूपमस्ति। विषयी इत्युक्ते किमस्ति? विषयी इत्युक्ते तत्र शीङ्गशयने, शीङ्गस्वप्ने, वस्तुतः वयं शेते इति शयनं कुर्मः इति अस्ति। वस्तुतः शेते इति स्वप्नं पश्यति इति अर्थः भवति खलु। तत्र शीङ् इति धातोः अर्थः कः अस्ति? पश्यतु, अदादिगणे अस्ति शेते शयाते शेरते, शेषे शयाते शेध्वे, शये शेवहे शेमहे इति सिद्धरूपमस्ति। शीङ् स्वप्ने इति धातोः अर्थः स्वप्ने अस्ति। धातोः अर्थः स्वप्ने अस्ति, परन्तु प्रयोगे टु स्लीप् इत्यर्थे शेते इति शब्दस्य प्रयोगं कुर्मः। तर्हि शी धातु अदादिप्रकरणे भवति। तत्र वि उपसर्गपूर्वक शी धातु अस्ति। वि उपसर्गपूर्वक, वि इति उपसर्गः, तदनन्तरं शी इति धातुः। वि शी इति भवति। वि शी इति अनन्तरं निनि प्रत्ययः। निनि प्रत्ययस्य अनुबन्धलोपे इन्, विशीन इति भवति। विशीन इति भवति। सार्वधातुकार्थधातुकयोः इति सूत्रेण तत्र गुणः भवति। तत्र ईकारस्य गुणः भवति। ईकारस्य गुणः भवति, एकारः भवति, अयादेशः भवति। वि अनन्तरं तत्र सार्वधातुकार्थधातुकयोः इति गुणे किं भवति? शे इति भवति, इन् इति भवति। विशे इन्। अयादेशः, एकारस्य अयादेशः। वि श विषय इति भवति खलु। विषे इत्यस्य अयादेशे शय इति भवति। विषय इन्, इदानीं सम्यक्। विषय इन् इति भवति, विषयिन् इति भवति, विषयिन् इति भवति। तत्र विषयिन् इति स्थिते तत्र अयादेशः भवति, विषयिन् इति भवति। तत्र स्वादिकार्ये तत्र किं भवति? विषयिन् इति भवति। प्रातिपदिकं किं भवति? वि श य विषयिन् इति भवति। इति प्रातिपदिकं भवति। विषयिन् इति प्रातिपदिकं भवति। तत्र शय इति अस्ति, शय इति जायते। तत्र दीर्घः, तत्र उपधा दीर्घः भवितुम् अर्हति, परन्तु तस्य पुनः तदेव उक्तं, तत्र अधोपधायाः इति वृद्धिः भवितुम् अर्हति। तत्र वृद्ध्यभावः निपातनात् इति उक्तं। तत्र वृद्ध्यभावः निपातनात् इत्युक्ते तत्र विशेषरूपेण यः शयनं करोति सः विषयी इति अस्ति। विशेषरूपेण यः शयनं करोति तस्य शयने किञ्चित् वैशिष्ट्यं स्यात्। तादृशं कश्चन शयनं करोति तर्हि किञ्चित् अधिककालं शयनं करोति वा भवतु, अथवा किञ्चित् भिन्नप्रकारेण शरीराकृतिं कृत्वा शयनं करोति इति वा भवतु। एनिवे तादृशार्थः विषयी इति अस्ति। वृद्ध्यभावः तत्र निपातनम् अस्ति, निपातितमस्ति। तत्र वृद्ध्यादिगणे तत्र गणे वृद्धिः नास्ति, गणे वृद्धिः नास्ति। विषयी इत्येव रूपमस्ति। गणपाठं पश्य, गणपाठे तु विषयी इत्येव रूपं दत्तमस्ति इति कृत्वा अत्रापि
तदेव रूपं भवति अविषायी विषयी इति पश्यतु अत्र विषयी इति अस्ति तेन कारणेन सः वृद्धिः न भवति रैट् एवं विषयी इति अपि शब्दः अस्ति विषयी इति अपि शब्दः अस्ति विषयी इति तत्र एवमस्ति शिञ् धातुः अस्ति शिञ्बन्धने इति धातुः अस्ति शिञ्बन्धने इति धातोः वि उपसर्गपूर्वक शिञ्बन्धने इति धातोः निष्पन्नः शब्दः अस्ति विष तत्र शिञ् इति धातुः अस्ति खलु शिञ्बन्धने इति अस्ति शिञ् धातुः एकनिमेषः एवं धातुः अस्ति शिञ्बन्धने सि इति भवति वस्तुतः विषयी इति भवितव्यमस्ति विषयी इति भवितव्यमस्ति परन्तु तत्र षकारः निपात्यते प्रक्रियायाम् अहं दर्शयामि शिञ्बन्धने इति धातु तत्र रूपं भवति यदा टु टै टु बैण्ड् इत्यादि अर्थे इंटरलॉक इत्यादि अर्थे सिनोति इति शब्दः सिनोति सिनुतः सिन्वन्ति सिनोषि सिनुतः सिनुथ अनन्तरं पुनः किमस्ति सिनोमि सिनुवः सिनुमः सिन्वः इति रूपद्वयं सिनुमः सिन्मः उभयमध्ये अस्ति कृत्वा सिनुते सिन्वादे सिन्वते इत्यपि रूपमस्ति सिनोति इति एकः धातुः अस्ति धातोः परिचयः जातः वयम् अत्र प्रक्रियां प्रति गच्छामः अत्र शिञ्बन्धने अस्ति चेदपि धात्वादेः शः सः इति कृत्वा किं भवति तत्र वि सि इति भवति शिञ्बन्धने से इति भवति वि से इन् इति भवति वि से इन् भवति एवं विसय इन् भवति तत्र पुनः विसयिन् इति भवति तर्हि विसयिन् इति भवति चेत् पुनः तस्मात् सुप्रत्ययः सुप्रत्ययानन्तरं विसयी इति भवति विसयी इति रूपसिद्धिः भवति तत्र विषयी इति षकारः निपात्यते तदेव सूत्रे उक्तम् अत्र सकारस्य षकारं भवितुं किमपि निमित्तं नास्ति सकारस्य षकारनिमित्तं नास्ति अत्र यदा सकारः अस्ति अत्र सकारस्य षकारः भवितुं निमित्तं नास्ति तर्हि कथं षकारः तदर्थम् उक्तम् आचार्येण उक्तम् इह षत्वमपि एतद् वाक्यं पश्यतु इह षत्वमपि अत्र निपात्यते अत्र वि उत्तरसकारस्य षकारः निपात्यते कारण तदेव गणपाठे आचार्येण रूपं दत्तमस्ति यत्र गणपाठे यद् रूपं दत्तमस्ति तदेव अस्माभिः स्वीकर्तव्यं तर्हि किं ज्ञातव्यं सकारस्य षकारः निपात्यते निपातनं भवति तत्र इति तस्य आशयः अग्रे तत्र रूपद्वयमस्ति परिभावी इत्यपि अस्ति परिभवी इत्यपि अस्ति तर्हि विशेषेण यः बन्धनं करोति सः विषयी इति अस्ति विशेषेण बन्धनं करोति इति विशेषी विशेषेण सिनोति इति विषयी विशेषेण सिनोति इति विषयी अग्रे परिभावी परिभवी अत्र वृद्धि अस्ति वृद्धि नास्ति इति रूपद्वयं भावी इत्यत्र वृद्धि अस्ति भवी इत्यत्र वृद्धि नास्ति एतदपि निपातनमस्ति वृद्ध्यभावः पाक्षिकः वृद्ध्यभावः अपि निपात्यते निपातनमस्ति तत्र धातुः अस्ति भूधातु भूधातु इदानीं दर्शनीयं नास्ति परि इति उपसर्गः परि उपसर्गपूर्वक भू धातु इन्
प्रत्ययः एवमस्ति स्थितिः परि निनि अस्ति खलु परि उपसर्गपूर्वक भू धातोः इन् प्रत्ययः निनि प्रत्ययः परि भू इन् परि भूसत्तायाम् इति धातु तत्र किं भवति ओ भवति परि भो इन् इति भवति अवादेशः भवति परि भव परिभव परि अनन्तरं धातु भव अनन्तरम् इन् इति भवति प्रातिपदिकं पश्यतु परिभविन् इति भवति परिभविन् इति भवति तत्र परि तत्र उकारः अस्ति तत्र एतदस्ति उकारस्य किं भवितुमर्हति तत्र यदा उकारस्य वृद्धिः अस्ति तत्र गुणः अपि अस्ति तत्र परिभविन् इति उकारस्य वृद्धिपक्षे परिभाविन् इति रूपं भवति उकारस्य गुणपक्षे वृद्धिपक्षे तु औकारः आवादेशः भवति इति भवति यदा एतद् गुणपक्षः अत्र गुणपक्षे किं रूपं भवति परिभवि परिभविन् इति भवति एषः गुणपक्षः परिभविन् इति गुणः भवति चेत् इति एकः पक्षः अस्ति अर्थात् भूधातोः सार्वधातुकगुणः गुणे भूत्वा तत्र एवं भवति एकं गुणपक्षः भवति अपरपक्षः अस्ति नीनि अस्ति खलु तर्हि अचोजिनिति इति सूत्रेण तत्र वृद्धिः भवति चेत् किं भवति तत्र फकारोत्तरं तत्र वृद्धिः भवति चेत् किं भवति गुणः भवति चेत् आविति भवति किमिति आव न श्रूयते सत्यं रैट् आं तदस्ति अहं चिन्तितवान् मम कोऽपि दोषः जातः एवम् आव् भवति चेत् तत्र भाव इति भवति एवं परिभाव इति भवति रूपं परिभाविन् इति एवं प्रक्रिया इति रूपद्वयमस्ति परिभाविन् उभयदापि परिभवी इति भवति सिद्धरूपम् अन्यथा सुप्रत्ययः भवति चेत् परिभावी इति सिद्धरूपम् तर्हि अत्र वृद्धिः तु भवत्येव वृद्धि अभावः यः अस्ति सः वृद्ध्यभावः निपातितः वृद्धिः तु भवति वृद्धि अभावः निपातितः तत्र एवं सिद्धरूपं भवति परिभावी इति सिद्धरूपं तर्हि परिभवी इति वृद्ध्यभावः परिभावी इति वृद्धि तर्हि उभय तत्र वृद्ध्यभावः कीदृशः अस्ति निपातितः इति अस्ति निपातितः अस्ति परिभावी इति परिपाक्षिकः वृद्ध्यभावः निपात्यते पार्श्विकः वृद्ध्यभावः निपात्यते इति उक्तमत्र तदा एवं तत्र विवरणमस्ति तदनन्तरं पुनः अग्रिमः गणः पचादिः गणः आकृतिगणः इति उक्तं पचादिः आकृतिगणः आकृतिगणः इत्युक्ते किं भवति आकृतिगणः इत्युक्ते एवमस्ति पश्यतु गणपाठे शब्दं दृष्ट्वा रूपं दृष्ट्वा प्रातिपदिकं दृष्ट्वा तद आधारेण रूपसिद्धिः इति एकः प्रकारः अपरं तु रूपं दृष्ट्वा एषः शब्दः एतस्मिन् गणे भवति इति निर्धारणम् आकृतिगणः इत्युच्यते आकृतिगणः इति तदस्ति आकृतिगणः इति कदाचित् शब्दः गणे न भवति परन्तु
रूपं दृष्ट्वा एवं अस्माभिः तत्र करणीयं भवति। आकृतिगणः इति तदुच्यते। तत्र आकृतिगणस्य तद् वैशिष्ट्यमस्ति। पचादिगणः आकृतिगणः अस्ति। पचादिगणः आकृतिगणः तत्र एवं तस्मिन् गणे कति धातवः भवन्ति इति कोऽपि निर्धारणं नास्ति। तस्मिन् गणे कति धातवः भवन्ति आकृतिगणे वयं वक्तुं न शक्नुमः। तत्र आकृतिं दृष्ट्वा करणीयम्। आकृति नाम किमस्ति? सिद्धरूपम्। आकृति नाम सिद्धरूपम्। आकृति इत्युक्ते सिद्धरूपं। सिद्धरूपं दृष्ट्वा अस्माभिः तत्र अनुमानं करणीयम्। एषः अस्माभिः करणीयं न, आचार्यैः कृत्वा स्थापितमस्ति। अस्माभिः केवलं पठनीयम्। इदानीं भवन्तः इदानीं महोदय पठनमेव दुष्करम्, इदानीं पुनः आकृतिगणस्य अनुमानं कर्तुमपि वयं गच्छामः चेत् तथा करणीयं नास्ति किमपि। तत्सर्वम् आचार्यैः कृतमस्ति। अस्माभिः केवलं पुस्तकं द्रष्टव्यं, तावदेव प्रष्टव्यं। तत्र आकृतिगणः लिखितः अस्ति। तत्र एवं चिन्ता न कर्तव्या। एवमस्ति। तर्हि एवं तस्य कृते प्रमाणं किमस्ति इति वदति। तत्र आचार्यस्य सूत्रद्वयमस्ति। शिवशमरिष्टस्य करे इति एकं सूत्रं, कर्मणि घटो अठच् इति अपरं सूत्रं। तत्र पश्यतु, तत्र एकं वैशिष्ट्यं नाम तत्र सूत्रद्वयं। तत्र करे इति शब्दः अस्ति एकत्र, घटः इति शब्दः अस्ति अपरत्र। शिवशमरिष्टस्य करे इति सूत्रार्थः महत्वपूर्णः नास्ति। अस्माकं तस्मिन् सूत्रे प्रयुक्तः शब्दः द्रष्टव्यः। सः करः इति शब्दः तत्र आगतः, घटः इति शब्दः आगतः। तत्र एतौ द्वौ अपि शब्दौ तत्र करधातु कृधातोः निष्पन्नः शब्दः अस्ति। कृधातोः तत्र करः इति शब्दः निष्पद्यते। तदनन्तरं पुनः अपरः घट इति धातु, घट धातोः तत्र घट इति शब्दः निष्पद्यते। एतयोः द्वयोः अपि शब्दयोः, एतयोः द्वयोः अपि धातोः पचादिगणे पाठः नास्ति। तथापि किमस्ति? परन्तु आचार्यः स्वयमेव तत्र अच् प्रत्ययान्तस्य प्रयोगं कृतवान्। पश्यतु, कृधातोः अच् प्रत्ययः कृतः। आचार्यः स्वयमेव कर इति शब्दस्य प्रयोगं कृतवान्। कथं? पश्यतु, कृ इति अस्ति धातु, तस्मात् अच् इति प्रत्ययः अस्ति। अच् इति प्रत्ययः अस्ति। तर्हि कृ आ तत्र गुणः, सार्वधातुकगुणः। सार्वधातुकगुणः भवति चेत् रबर्त्वमपि भवति चेत् कार्य आ एवं कर इति प्रातिपदिकं भवति। कार्य आ कर इति प्रातिपदिकं भवति। वस्तुतः कृ धातु पचादिगणे नास्ति। पचादिगणे कृ धातु नास्ति। पचादिगणे कृ धातु नास्ति चेदपि तत्र अच् प्रत्ययः कृतः आचार्येण। तस्मात् पचादिगणः आकृतिगणः इति अस्माभिः स्वीकरणीयं। किमर्थं? सिद्धरूपं दृष्ट्वा अस्माभिः तत्र योजनीयम्। इदानीं करः इति शब्दः अचादिगणे अस्ति, करणीयं। किमर्थं? धातुपाठे नास्ति, तथापि आचार्यः एवं प्रयोगं कृतवान्। एवमेवम् आचार्यः घट इति धातु, तस्मादपि एवमेवं कृतवान्। पश्यतु, अत्र तत्र धातु अस्ति, घट इति धातु अस्ति। घट इति धातु, तस्मात् अच् प्रत्ययः। तत्र अच् प्रत्ययः भवति चेत् एवं घट इति शब्दः भवति। एवमेवं शब्दः भवति। पश्यतु, घट धातु पचादिगणे नास्ति। पचादिगणे नास्ति चेदपि आचार्यः रूपं निष्पादितवान्। आचार्यस्य प्रयोगः अस्ति, सूत्रे अस्ति। किं? कर्मणि घटो अठच् इति सूत्रे घटशब्दः प्रयुक्तः। तर्हि आचार्यः अच् प्रत्ययं कृतवान्। परन्तु स धातुः तु पचादिगणे नास्ति। पचादिगणे धातुः नास्ति चेदपि अच् कृतवान्। तस्मात् एतद् उदाहरणद्वयम्, एतद् ज्ञापकद्वयं। कस्य कृते ज्ञापकद्वयं? पचादिगणः
आकृतिगणः इत्यस्य पचादिगणः आकृतिगणः इत्यस्य किमस्ति ज्ञापकमस्ति एतद्वयम् अर्थात् सिद्धरूपं दृष्ट्वा अस्माभिः अनुमानं करणीयं के शब्दाः पचादिगणे सन्ति इति सिद्धरूपं दृष्ट्वा अनुमानं करणीयं तादृशगणस्य नाम अस्ति आकृतिगणः इति उच्यते सामान्यतः गणपाठः भवति भिन्नम् आकृतिगणः इति किञ्चित् भिन्नं भवति तर्हि एवम् उक्तं पचातिः आकृतिगणः शिवशमरिष्टस्य करे कर्मणि घटो अटच इति सूत्रयोः करोतेः घटेः च अच् प्रयोगात् इति अस्ति करोतेः इति कृ धातोः घटेः घट धातोः च अच् प्रयोगात् आचार्यः स्वयमेव अच् प्रत्ययस्य प्रयोगं कृतवान् इति कारणेन इति तत्र अस्ति इतोपि अच् प्रत्यये परे तत्र आकृतिगणं दर्शयितुम् इतोपि एकं प्रमाणम् अस्ति अच् प्रत्यये परे यङ् लुक् विधानाच्च अच् प्रत्यये परे यङ् लुक् विधानाच्च एतस्मिन् विषये अहं मम अग्रिमे वर्गे अहं विवरणं करिष्यामि सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। धन्यवादः।